ஸ்ரீ விஷ்ணு சஹஸ்ரநாம ஸ்தோத்திரம் 31, 32, 33 சந்தை. அமிர்தாம்ஷுத்பவோ பானுः அமிர்தாம்ஷுத்பவோ பானுः அமிர்தாம்ஷுத்பவோ பானுः சசபிந்துः சுரேஸ்வரः சசபிந்துः சுரேஸ்வரः சசபிந்துः சுரேஸ்வரः औषधं जगतः सेतुः औषधं जगतः सेतुः औषधं जगतः सेतुः सत्यधर्मपराक्रमः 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 अमृतांशुद्भवो भानुः शशबिन्दुः सुरेश्वरः औषधं जगतः सेतुः सत्यधर्मपराक्रमः भूतभव्यभवन्नाथः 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 पवनः पावनो नलः पवनः पावनो नलः पवनः पावनो नलः कामः कामकृत्कान्तः कामः कामकृत्कान्तः कामः कामकृत्कान्तः कामः कामप्रदः प्रभुः कामः कामप्रदः प्रभुः कामः कामप्रदः प्रभुः भूतभव्यभवन्नाथः पवनः पावनो नलः कामः कामकृत्कान्तः कामः कामप्रदः प्रभुः युगादिकृत्युगावर्तो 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 नैकमायो महाशनः नैकमायो महाशनः नैकमायो महाशनः अदृश्यो व्यक्तरूपश्च अदृश्यो व्यक्तरूपश्च अदृश्यो व्यक्तरूपश्च सहस्रजिदनन्तजित् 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 युगादिकृत्युगावर्तो नैकमायो महाशनः अदृश्यो व्यक्तरूपश्च सहस्रजिदनन्तजित् अमृतांशुद्भवो भानुः शशबिन्दुः सुरेश्वरः औषधं जगतः सेतुः सत्यधर्मपराक्रमः भूतभव्यभवन्नाथः पवनः पावनो नलः कामः कामकृत्कान्तः कामः कामप्रदः प्रभुः युगादिकृत्युगावर्तो नैकमायो महाशनः अदृश्यो व्यक्तरूपश्च सहस्रजिदनन्तजित्. ஸ்ரீ விஷ்ணு சஹஸ்ரநாம ஸ்தோத்திரம் 34, 35, 36 ஸ்லோகங்கள் சந்தை. इष्टो विशिष्टशिष्टेष्टः इष्टो विशिष्टशिष्टेष्टः इष्टो विशिष्टशिष्टेष्टः शिखण्डी नहुषो वृषः शिखण्डी नहुषो वृषः शिखण्डी नहुषो वृषः क्रोधः क्रोधकृत्कर्ता क्रोधः क्रोधकृत्कर्ता क्रोधः क्रोधकृत्कर्ता विश्वबाहुर्महीधरः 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 इष्टो विशिष्टशिष्टेष्टः शिखण्डी नहुषो वृषः क्रोधः क्रोधकृत्कर्ता विश्वबाहुर्महीधरः अच्युतः प्रथितः प्राणः अच्युतः प्रथितः प्राणः अच्युतः प्रथितः प्राणः प्राणदो वासवानुजः प्राणदो वासवानुजः प्राणदो वासवानुजः अपान्निधिरधिष्ठानम् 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 अप्रमत्तः प्रतिष्ठितः अप्रमत्तः प्रतिष्ठितः अप्रमत्तः प्रतिष्ठितः अच्युतः प्रतितः प्राणः प्राणदो वासवानुजः अपान्निधिरधिष्ठानमप्रमत्तः प्रतिष्ठितः स्कन्दस्कन्दधरो धुर्यो स्कन्दस्कन्दधरो धुर्यो स्कन्दस्कन्दधरो धुर्यो वरदो वायुवाहनः वरदो वायुवाहनः वरदो वायुवाहनः वासुदेवो बृहद्भानुर्वासुदेवो बृहद्भानुर्वासुदेवो बृहद्भानुर् आदिदेवः पुरन्दरः
आदिदेवः पुरन्दरः आदिदेवः पुरन्दरः स्कन्दस्कन्दधरो धुर्यो वरदो वायुवाहनः वासुदेवो बृहद्भानुरादिदेवः पुरन्दरः इष्टो विशिष्टः शिष्टेष्टः शिखण्डी नहुषो वृषः क्रोधः क्रोधकृत्कर्ता विश्वबाहुर्महीधरः अच्युतः प्रतितः प्राणः प्राणदो वासवानुजः अपान्निधिरधिष्ठानमप्रमत्तः प्रतिष्ठितः स्कन्दस्कन्दधरो धुर्यो वरदो वायुवाहनः वासुदेवो बृहद्भानुरादिदेवः पुरन्दरः. శ్రీ విష్ణు సహస్రనామ స్తోత్రం 37, 38, 39 శ్లోకంகள் சந்தை. அசோகஸ்தாரணஸ்தாரः அசோகஸ்தாரணஸ்தாரः अशोकस्तारणस्तारः शूरः शौरिर्जनेश्वरः शूरः शौरिर्जनेश्वरः शूरः शौरिर्जनेश्वरः अनुकूलः शतावर्तः अनुकूलः शतावर्तः अनुकूलः शतावर्तः पद्मी पद्मनिभेक्षणः पद्मी पद्मनिभेक्षणः पद्मी पद्मनिभेक्षणः अशोकस्तारणस्तारः शूरः शौरिर्जनेश्वरः अनुकूलः शतावर्तः पद्मी पद्मनिभेक्षणः पद्मनाभोऽरविन्दाक्षः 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 पद्मगर्भः शरीरभृत् पद्मगर्भः शरीरभृत् पद्मगर्भः शरीरभृत् महर्धिरुद्धो वृद्धात्मा महर्धिरुद्धो वृद्धात्मा महर्धिरुद्धो वृद्धात्मा महाक्षो गरुडध्वजः महाक्षो गरुडध्वजः महाक्षो गरुडध्वजः पद्मनाभोऽरविन्दाक्षः पद्मगर्भः शरीरभृत् महर्धिरुद्धो वृद्धात्मा महाक्षो गरुडध्वजः अतुलः शरभो भीमः अतुलः शरभो भीमः अतुलः शरभो भीमः समयज्ञो हविर्हरिः समयज्ञो हविर्हरिः समयज्ञो हविर्हरिः सर्वलक्षणलक्षण्यो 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 लक्ष्मीवान् समितिञ्जयः लक्ष्मीवान् समितिञ्जयः लक्ष्मीवान् समितिञ्जयः अतुलः शरभो भीमः समयज्ञो हविर्हरिः सर्वलक्षणलक्षण्यो लक्ष्मीवान् समितिञ्जयः अशोकस्तारणस्तारः शूरः शौरिर्जनेश्वरः अनुकूलः शतावर्तः पद्मी पद्मनिभेक्षणः पद्मनाभोऽरविन्दाक्षः पद्मगर्भः शरीरभृत् महर्धिरुद्धो वृद्धात्मा महाक्षो गरुडध्वजः अतुलः शरभो भीमः समयज्ञो हविर्हरिः सर्वलक्षणलक्षण्यो लक्ष्मीवान् समितिञ्जयः. ஸ்ரீ விஷ்ணு சஹஸ்ரநாம ஸ்தோத்திரம் 40, 41, 42 ஸ்லோகங்கள் சந்தை. விக்ஷரோரோஹிதோ மார்கோ விக்ஷரோரோஹிதோ மார்கோ विक्षरोरोहितो मार्गो हेतुर्दामोदरः सहः हेतुर्दामोदरः सहः हेतुर्दामोदरः सहः महीधरो महाभागो महीधरो महाभागो महीधरो महाभागो वेगवानमिताशनः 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 विक्षरोरोहितो मार्गो हेतुर्दामोदरः सहः महीधरो महाभागो वेगवानमिताशनः उद्भवः क्षोभणो देवः उद्भवः क्षोभणो देवः उद्भवः क्षोभणो देवः श्रीगर्भः परमेश्वरः श्रीगर्भः परमेश्वरः श्रीगर्भः परमेश्वरः करणं कारणं कर्ता करणं कारणं कर्ता
करणं कारणं कर्ता विकर्ता गहनो गुहः विकर्ता गहनो गुहः विकर्ता गहनो गुहः उद्भवः क्षोभणो देवः श्रीगर्भः परमेश्वरः करणं कारणं कर्ता विकर्ता गहनो गुहः व्यवसायो व्यवस्थानः व्यवसायो व्यवस्थानः व्यवसायो व्यवस्थानः संस्थानस्थानदो ध्रुवः संस्थानस्थानदो ध्रुवः संस्थानस्थानदो ध्रुवः परर्धिः परमस्पष्टः परर्धिः परमस्पष्टः परर्धिः परमस्पष्टः तुष्टः पुष्टः शुभे क्षणः तुष्टः पुष्टः शुभे क्षणः तुष्टः पुष्टः शुभे क्षणः व्यवसायो व्यवस्थानः संस्थानस्थानदो ध्रुवः परर्धिः परमस्पष्टस्तुष्टः पुष्टः शुभे क्षणः विक्षरोरोहितो मार्गो हेतुर्दामोदरः सहः महीधरो महाभागो वेगवानमिताशनः उद्भवः क्षोभणो देवः श्रीगर्भः परमेश्वरः करणं कारणं कर्ता विकर्ता गहनो गुहः व्यवसायो व्यवस्थानः संस्थानस्थानदो ध्रुवः परर्धिः परमस्पष्टस्तुष्टः पुष्टः शुभे क्षणः శ్రీ విష్ణు సహస్రనామ స్తోత్రం 43, 44, 45 శ్లోకంகள் சந்தை. రామో విరామో విరతో రామో విరామో విరతో రామో విరామో విరతో మార్గో నేయో నయోన్నయః మార్గో నేయో నయోన్నయః మార్గో నేయో నయోన్నయః వీరశక్తిమతాం శ్రేష్ఠో వీరశక్తిమతాం శ్రేష్ఠో వీరశక్తిమతాం శ్రేష్ఠో ధర్మో ధర్మవిదుత్తమః ధర్మో ధర్మవిదుత్తమః ధర్మో ధర్మవిదుత్తమః రామో విరామో విరతో మార్గో నేయో నయోన్నయః వీరశక్తిమతాం శ్రేష్ఠో ధర్మో ధర్మవిదుత్తమః వైకుంఠః పురుషః ప్రాణః వైకుంఠః పురుషః ప్రాణః వైకుంఠః పురుషః ప్రాణః ప్రాణదః ప్రణమః పృథుః ప్రాణదః ప్రణమః పృథుః ప్రాణదః ప్రణమః పృథుః హిరణ్యగర్భః శత్రుఘ్నో హిరణ్యగర్భః శత్రుఘ్నో హిరణ్యగర్భః శత్రుఘ్నో వ్యాప్తో వాయురధోక్షజః వ్యాప్తో వాయురధోక్షజః వ్యాప్తో వాయురధోక్షజః వైకుంఠః పురుషః ప్రాణః ప్రాణదః ప్రణమః పృథుః హిరణ్యగర్భః శత్రుఘ్నో వ్యాప్తో వాయురధోక్షజః ఋతుః సుదర్శనకాలః ఋతుః సుదర్శనకాలः ఋతుః సుదర్శనకాలः పరమేష్ఠీ పరిగ్రహः పరమేష్ఠీ పరిగ్రహः పరమేష్ఠీ పరిగ్రహः ఉగ్రసంవత్సరో దక్షో ఉగ్రసంవత్సరో దక్షో ఉగ్రసంవత్సరో దక్షో విశ్రామో విశ్వదక్షిణః విశ్రామో విశ్వదక్షిణః విశ్రామో విశ్వదక్షిణః ఋతుః సుదర్శనః కాలః పరమేష్ఠీ పరిగ్రహः ఉగ్రసంవత్సరో దక్షో విశ్రామో విశ్వదక్షిణః రామో విరామో విరతో మార్గో నేయో నయోన్నయః వీరశక్తిమతాం శ్రేష్ఠో ధర్మో ధర్మవిదుత్తమః వైకుంఠః పురుషః ప్రాణః ప్రాణదః ప్రణమః పృథుః హిరణ్యగర్భః శత్రుఘ్నో వ్యాప్తో వాయురధోక్షజః ఋతుః సుదర్శనః కాలః పరమేష్ఠీ పరిగ్రహः ఉగ్రసంవత్సరో దక్షో విశ్రామో విశ్వదక్షిణః